रूपं परच्छिद्रसायनमयं चेतोहरं शृण्वतां सद्यः प्रेरयते मतिं मदयते makes their mati, their buddhi immediately very happy. रोमाञ्चयति अङ्गकं व्यासिञ्चति अपि शीतबाष्पविसरैः आनन्दमूर्च्छोद्भवैः. That's sloka number 6. Sloka number 7. एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्म ज्ञानमयात् वृषोत्तरमतरो योगीश्वरैर्गीयते सौन्दर्येकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर् निश्रममेव विश्वपुरुषैः लभ्या रमावल्लभ. एवं भूततया